श्री गजेंद्र मोक्ष प्रारंभ। श्री शुकवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जगमन्यनुशिक्षितम्। श्री गजेंद्रोवाच ओम नमो भगवते तस्मै यद् एतच्चदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यस्वात्मनेदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितम् अविद्यद्रक्साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृतस्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे विभिराजते विभो न यस्य देवार्षयो पदं विदुर्जन्तु पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गाः मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणम्बने भूतात्मभूता सुहृद समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय निष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारलच्छिन्नचिदोष्मपाय तत्क्षोभविस्फूर्जितमानसाय निष्कर्मभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि माद्रक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाच्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फलगव्या च कलया कृतः यथार्चिशोग्ने सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनखानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चाशन्
निषेदशेषो जयतादशेष जिजीविषेनाममिहामुया किम् अन्तर्बहिश्चाव्रतये भयोन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वस्रजं विश्वम् अविश्वं विश्ववेदशम् विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगीशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवीगो शक्तित्रियायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये तदिन्द्रियाणामनवाप्यवर्त्मने नायं वेदस्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकुवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदुपशस्रपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवास स्तोत्रं निशम्य दिव्यजयसस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽव्यगमदाशि यतो गजेन्द्रः शोन्तसरस्युरुबलेन गृहीतार्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छान् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमज सहसावतीर्य सङ्ग्राहमाशु सरस कृपयोञ्जहार ग्राहा विपाटितमुखाद्धरणा गजेन्द्रं सम्पश्यतां हरिरमो मुच दुश्रियाणाम् श्रीगजेन्द्रमोक्षं